श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः। ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते। मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः। प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः। अस्थानस्नेहकारुण्यधर्माधर्मधिया कुलं पार्थं प्रपन्नमुक्ति उद्दिश्य शास्त्रावतरणं कृतम्। यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुने यन्नमामि तम्। यतिपरिबृढो यद्गीतानामदर्शयदञ्जसा निगमपरिषन्नेदीयां सन्निरामयमाशयम्। जनापदवीयातायातश्रमापहरान् धियं जनयतु समे देवः श्रीमान् धनञ्जयसारथिः। अनुचितपदवीभिश्चिन्तयित्वा प्रयातान्यलमलमतिमात्रत्रासचिन्ताविषादैः उपनिषदमुदारामुद्वमन् पाण्डवार्थं शरणमुपगतान्नस्त्रायते शार्ङ्गधन्वा। सन्तः सारलिहश्चित्ततमः प्रमथिनीमिमाहं भजन्तु भगवद्गीता भाष्यतात्पर्यचन्द्रिकाम्। श्रीमद्गीताभाष्ये प्रथमाध्यायः तत्र प्रथमः श्लोकः तत्रत्यः अवतारिकाभागः क्रमप्राप्तविविधविचित्रानन्तभोग्यभोक्तृवर्गपरिपूर्णनिखिलजगदुदयविभवलयलीलः परं ब्रह्म इत्याकारक पंक्तेः अवलोकनम्। तत्र आदितः एकवारम् अनुसन्धानमिति चेत् श्रियः पतिः निखिलहेयप्रत्यनीककल्याणैकतानः स्वेतरसमस्तवस्तुविलक्षणानन्तज्ञानानन्दैकस्वरूपः स्वाभाविकानवधिकातिशयज्ञानबलैश्वर्यवीर्यशक्तितेजः प्रभृत्यसङ्ख्येयकल्याणगुणगणमहोदधिः स्वाभिमतानुरूपैकरूपाचिन्त्यदिव्याद्भुतनित्यनिरतिशयौज्ज्वल्यसौन्दर्यसौगन्ध्यसौकुमार्यलावण्ययौवनाब्जनन्तगुणनिधिदिव्यरूपः स्वोचितविविधविचित्रानन्ताश्चर्यनित्यनिरवद्यापरिमितदिव्यभूषणः स्वानुरूपा संख्येया चिन्त्यशक्तिनित्यनिरवद्यनिरतिशयकल्याणदिव्यायुधः स्वाभिमतानुरूपनित्यनिरवद्यस्वरूपरूपगुणैर्भवैश्वर्यशीलाद्यनवधिकातिशया संख्येयकल्याणगुणगणश्रीवल्लभः ससङ्कल्पानुविधायि स्वरूपस्थितिप्रवृत्तिभेदाशेषशेषतैकरतिरूपनित्यनिरवद्यनिरतिशयज्ञानक्रियैश्वर्याद्यनन्तगुणगणापरिमित सूरिभिः अनवरताभिष्टुतचरणयुगलः वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः स्वोचितविविधविचित्रानन्तभोग्यभोगोपकरणभोगस्थानसमुद्धानन्ताश्चर्यानन्तमहाविभवानन्तपरिमाण नित्यनिरवद्याक्षरपरमव्योमनिलयः
विविध विचित्रानंत भोग्य भोक्तृवर्ग परिपूर्ण निखिल जगदुदय विभवलय लीला परम ब्रह्म पुरुषोत्तमो नारायणः परमव्योम निलयः इत्येतावत्पर्यन्तं दृष्टमासीत्। तत्र अंततो वैशेषिकादिभिरपि घटेश्वरगत संयोग विभाग द्वित्व द्विपृथक्त्वादि कार्येषु ईश्वरस्यैव निमित्तोपादानत्वञ्च अभ्युपगतमिति न कश्चिदस्मन्मते दोषः। तथा बुद्धिपूर्वक सुखोत्पादनावपि द्रष्टव्यम्। अनंत महाविभव अनंत परिमाण नित्य निरवध्य अक्षर परम व्योम निलयः इति उपवादन वेलायां सः परमपुरुषः विविध विचित्रानंत भोग्य भोक्तृवर्ग परिपूर्ण निखिल जगदुदय विभवलय लीलः इत्युक्तम्। लीलात्वं लीलया जगत् सृष्टि स्थित्यादौ स्थिति लये च परमपुरुषः कारणं भवति। कीदृशं कारणं भवति इति जिज्ञासायां सत्यां निमित्तकारणमपि स एव भवति, उपादानकारणमपि स एव भवति। अभिन्ननिमित्तोपादानरूपेण सः परमपुरुषः परम ब्रह्म पुरुषोत्तमो नारायणः जगत् सृजति। अभिन्न निमित्तोपादान रूप कारणभूतः सन् जगत् सृजति। स्थितौ लये च तस्यैव निमित्तकारणत्वं तस्यैव उपादानकारणत्वम्। यतोहि सः स्वयमेव बहु भवति इत्येवं रूपेण प्रतिज्ञां करोति। श्रुत्यनुगुणमेव अस्माभिः उपपादनीयम्। शब्दः श्रुतिः परमं प्रमाणम्। अनुमानादिकं निखिलमपि तदायत्तम्। शब्दस्य एकस्यैव परमप्रमाणत्वात् शब्दरूपश्रुतौ उपादानकारणत्वस्य निमित्तकारणत्वस्य च परमपुरुषे एव अभिहितत्वात् स एव निमित्तकारणं स एव उपादानकारणं च। कदाचित् केचन तस्य परमपुरुषस्य निमित्तकारणत्वमात्रम् अङ्गीकुर्वन्ति, यथा नैयायिकाः। कुलालवत् केवलं जगन्निमित्तत्वमेव परमपुरुषस्य उपपादयन्ति। लोके अस्मदादीनां कारणत्वं यथा तत्तादृशं कारणत्वमेव परमपुरुषे उपपादयन्ति। अतः कुलालवदेव परमपुरुषः केवलं निमित्तकारणम् इत्येवं ब्रुवन्ति ते वैशेषिकाः नैयायिकाः। अतः तेषां मतदृष्ट्या अभिन्ननिमित्तोपादानत्वं परमपुरुषस्य विरुद्धरूपं कल्पितं भवति। अतः तान् प्रतिवक्ति यद्यपि ते नैयायिकाः विशेषतः वैशेषिकाः परमपुरुषस्य केवलं निमित्तत्वमेव उपपादयन्ति, तथापि तैरेव कुत्रचित्
निमित्तत्वम् उपादानत्वम् उभयमपि ईश्वरस्यैव अङ्गीकृतमेव। वयं सर्वत्रापि वदामः, भवन्तः केवलम् एकत्र तस्य निमित्तत्वम् उपादानत्वं च उपपादयन्ति। सम्पूर्णे जगति तत् निमित्तकारणं स्यात्, परन्तु घटेश्वरसंयोगरूपः कार्यः। घटः एकः भौतिकः पदार्थः, ईश्वरः विभुपदार्थः, ज्ञानस्वरूपः, ज्ञानगुणकः। ईश्वरः एवञ्च भौतिकपदार्थः घटः, अनयोः संयोगः। ईश्वरः विभुपदार्थः, विभुसंयोगः घटपदार्थे नाम भौतिके पदार्थे, संयोगः कार्यः। स च कार्यः भवति चेत् तदानीं कारणं किमिति वक्तव्यं। कारणं तु ईश्वरः एवं घटश्च। ययोः संयोगो भवति तौ द्वौ कारणं भवतः। एवमेव घटः अचेतनपदार्थः, ईश्वरः चेतनपदार्थः। अतः ईश्वर एव संयोगं प्रापयति, करोति, संयुक्तो भवति विभुत्वात्। अतः ईश्वरे एव निमित्तकारणत्वम्, ईश्वरघटयोः द्वयोः अपि समवायिकारणत्वं वक्तव्यम्। यथा कपालद्वयसंयोगे कपालद्वयं निमित्तक उपादानकारणं, तथा ईश्वरघटसंयोगे ईश्वरः एवं घटः इति उभयमेव उपादानकारणं नाम समवायिकारणं। तदानीं समवायिकारणत्वम् ईश्वरे घटे च भवति। स एव ईश्वरः निमित्तकारणमपि। सम्पूर्णजगत्कार्ये एव निमित्तकारणमिति चेत् संयोगकार्येपि स एव खलु ईश्वरसंयोगेपि। अतः ईश्वरसंयोगे ईश्वरस्य निमित्तकारणत्वात् निमित्तकारणत्वम् एवञ्च उपादानकारणत्वं नाम समवायिकारणत्वम् उभयमपि ईश्वरे अङ्गीकर्तव्यमेव तैरपि। अतः वेदान्तिभिः तैः एतदेवं कल्पितम् इति उपपादयितुं न शक्यते। तैरेव ईश्वरघटसंयोगे ईश्वरघटविभागे ईश्वरः एवञ्च घटः इति अत्र द्वित्वम् उत्पन्नं भवति। द्वित्वं कार्यम्, एकत्वं स्वरूपे विद्यमानं। द्वित्वं द्वयोः अपेक्षा बुद्ध्या द्वित्वं जायते। द्वित्वं कुत्र जायते? द्वित्वम् ईश्वरेऽपि जायते, घटेऽपि जायते। तदानीं द्वित्वं यत् उत्पन्नं तत्र समवायिकारणं किम्? ईश्वरः एवं घटश्च नाम निमित्तकारणम्, उपादानकारणमित्यर्थः। उपादानकारणं द्वित्वं तत्र भूत्। एवञ्च द्वित्वे उपादानकारणेन सह निमित्तकारणं कः? परमपुरुषः ईश्वरः एव। अतः निमित्तत्वम् उपादानत्वम् उभयम् एकस्मिन्नेव आगतम्। एवञ्च ईश्वरः पृथक्, घटः पृथक्। ईश्वरः कथं पृथक्? चेतनत्वात् पृथक्। घटः अचेतनत्वात् ईश्वरात् पृथक्। अतः पृथक्त्वं तत्र धर्मः। अतः एकत्वं पृथक्त्वं एकत्वं नास्ति, द्वित्वं पृथक्त्वम् इत्यादि कार्येषु ईश्वरस्य निमित्तत्वम् अपि वर्तते, उपादानत्वमपि वर्तते। तत् तैः वैशेषिकादिभिः अपि अङ्गीकृतमेव। अतः अस्माभिः वेदान्तिभिः खपोलकल्पितत्वेन रूपेण कुत्रचित् इदं कल्पितम्, इदं तु दोषपूर्णम्, कैश्चिद्भिरपि दार्शनिकैः अनङ्गीकृतत्वात् अभिन्ननिमित्तोपादानत्वरूपप्रमेयविशेषः नाङ्गीकर्तुं शक्यते इति वक्तुमपि न शक्यते। अतः तत्र दोषो नास्ति इति दर्शयन्ति।
अभ्युपगतमिति न कश्चित् अस्मन्मते दोषः। भवद्भिः कैश्चिद्भिरपि अनङ्गीकृतम् एकम् अभिन्ननिमित्तोपादानत्वम् अङ्गीकृतं, कपोलकल्पितत्वेन रूपेण अङ्गीकृतम्, अतः भवद्दर्शनं दुष्टम् इति वक्तुं न शक्यते। यदि अस्मन्मते दोषः तर्हि तन्मतेपि दोषः इति वक्तव्यो भवति। अत्यन्तप्राचीन वैशेषिकादिदर्शनेष्वपि निमित्तोपादानत्वम् एकस्मिन्नेव अङ्गीकृतं, तदपि विरुद्धम् इत्येवं रूपेण उपपादनीयं भवति। नाना तैः अनायत्या अङ्गीकृतमिति चेत् अस्माभिरपि अनायत्या अङ्गीकृतं, मार्गान्तरं नास्ति। परमपुरुषः एव स्वयं भवति इति श्रुतिः निगदति, परमपुरुषः एव सर्वं सृजति इति वक्ति। तर्हि एषः परमपुरुषः एव सङ्कल्पं करोति, सङ्कल्पं कृत्वा स्वयमेव बहु भवति। यथा कुलालः सङ्कल्पं करोति, अतः निमित्तकारणं मृदेव घटात्मना भवति, अतः उपादानकारणं मृत्। अत्र सूक्ष्मचिदचिद्विशिष्टं परं ब्रह्मैव स्थूलचिदचिद्विशिष्टरूपकार्यरूपेण भवति, अतः स्वयमेव बहु भवति। यदि एवं नोपपाद्यते तदानीं श्रुतिविरोधः। श्रुतिः एवम् उपपादयति, परन्तु वयं श्रुतिं परित्यज्य, श्रुत्यर्थं परित्यज्य केवलं परमपुरुषस्य निमित्तकारणत्वं कुलालवते इति उपपादयामः, तर्हि बहुस्यां प्रजायेय इत्यादि बहुभवनसङ्कल्पश्रुतिविरोधः सङ्गच्छते। अतः श्रुत्यनुगुणमेव अर्थोपपादनं कर्तव्यं, तत्तु अभिन्ननिमित्तोपादानत्वे एव सम्भवति। स्वयं बहु भवति, विकारं प्राप्नोति। विकारः विशेषणांशे, विशेष्यांशे विकारो नास्ति, सः निर्विकारः एव अवतिष्ठते। अतः निर्विकारश्रुतिः अपि रक्षितः भवति, श्रुतिः अपि रक्षिता भवति। एवञ्च बहुभवनसङ्कल्पादिश्रुतीनामपि उत्तमरीत्या समन्वयः अपि कृतो भवति। अतः तत्क्रमेणैव अस्माभिः अर्थानुसन्धानं कार्यम् इति च उपपाद्य अग्रे तादृशः विभवलयलीलः परं ब्रह्म पुरुषोत्तमो नारायणः। एवं ब्रह्मलक्षणयोगात् नारायणस्यैव परब्रह्मत्वं दर्शयन्। एतादृशब्रह्मलक्षणं जगदुत्पत्तिस्थिति लयकारणत्वरूपं यतो वा इमानि भूतानि जायन्ते इत्यादि श्रुतिना उपपादितं, श्रुत्या उपपादितं तादृशं ब्रह्मलक्षणं नारायणे एव समन्वितं भवति। ब्रह्मलक्षणयोगः नारायणे अस्ति, अतः तस्यैव परब्रह्मत्वं दर्शयन् किमिति परं ब्रह्म नारायणः इति दर्शयन् सः किमकरोत्? जगत् सृष्ट्वा सब्रह्मात्मक सद्ब्रह्मात्मादि सामान्य शब्दानाहं नारायणाख्यविशेषपर्यवसानं च सूचयन् नारायणः परं ब्रह्म इति श्रुत्यनुकारिणः नारायणः परं ब्रह्म गीताशास्त्रेः समीरितः इति शास्त्रार्थसंग्रहश्लोकस्य प्रपञ्चनमिह
क्रियते इति ज्ञापयन् उक्तैः प्रकारैः समाख्यात्रयमस्यैव सङ्गतमिति च उदाहरन् उक्तेष्वर्थेषु वाः समाख्यात्रयं प्रमाणयन् परं ब्रह्म परं धाम पवित्रं परमं भवान् प्रथितः पुरुषोत्तमः एष नारायणः श्रीमान् इत्यमीषां कृष्णैकविषयत्वं च दर्शयन् अभेदश्रुतीनां भेदश्रुतीनां घटकश्रुतीनां कारणशोधक उपासनश्रुतीनां च निष्कृष्टमर्थं सङ्गृह्णाति परं ब्रह्म पुरुषोत्तमो नारायण इति सर्वसामानाधिकरण्यं सर्ववैलक्षण्यं च सर्वान्तर्यामित्वेन उपपन्नमिति पदत्रयाभिप्रायः। अत एव अत्र प्रपञ्चबाधभेदाभेदादिनाः सामानाधिकरण्यं वदन्तो निरस्ताः। एको ह वै नारायण आसीन्न ब्रह्मानेशानः इत्यारभ्य तत्र ब्रह्मा चतुर्मुखो जायताः यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै इत्याद्युक्तकारणकलेबरप्रदान हितोपदेष्टृत्वादिकम् अभिप्रेत्य आह ब्रह्मादिस्थावरान्तमखिलं जगत् सृष्ट्वा इति। ब्रह्मसृज्यस्य स्थावरपर्यन्तस्य जगतः परमात्मसृज्यत्ववचनाः ब्रह्मादिकञ्चिकितः परमात्मा तत्सृजतीति सिद्धम्। श्रुतौ यत्र क्वापि सच्छब्दः ब्रह्मशब्दः सदेवेदमग्र आसीत्। ब्रह्म आत्मा इत्यादि सर्वेपि शब्दाः समानार्थकाः। एतेषां सर्वेषामपि सत् आत्मा ब्रह्म इत्यादीनां नारायणे पर्यवसानं नाम नारायणसामानाधिकरण्येनैव एतेषां सदादिशब्दानां प्रयोगः। नारायणः परं ब्रह्म इति ब्रह्मशब्दः नारायणे एव समन्वितं भवति इति दर्शयति। नाम कोऽर्थः ब्रह्मशब्दः नारायणे पर्यवस्यति। तत् कथं ज्ञायते? श्रुतौ निर्धारितं भवति। श्रुतिरेव नारायण उपनिषदि नारायणः परं ब्रह्म इति उपपादयति। नारायणं परं ब्रह्म इति वक्ति। तदेव अत्र नारायणः परं ब्रह्म कुत्र उपपादितः? शास्त्रे। कस्मिन् शास्त्रे? गीताशास्त्रे। अतः गीताशास्त्रस्य विषयः कः इति चेत् परं ब्रह्म नारायणः। यः आत्मशब्देन ब्रह्मशब्देन ज्ञायते सच्छब्देन च बहुत्र श्रुतिषु उपपादितः सः नारायणः एव इति स्पष्टरूपेण अस्मत्कृते
उपपाद्य अत्र दर्शयति शास्त्रे समीरितः एष एव। श्रुतौ कुत्रचित् भिन्न भिन्न शब्दैः उपपादनात् सन्देहः जागृतः भवेत्, तदानीं सामानाधिकरण्येन तेषां सर्वेषामपि शब्दानां नारायणे अन्वयो भवति इति बलादवगन्तव्यम्। एवं बलात् प्रमाणानुगुण्येन अवधारितस्य अर्थतत्त्वस्य गीताशास्त्रे सम्यक् उपपादनं कृतम्। नाम स एव नारायणः परं ब्रह्म, स एव शास्त्रेषु उपपादितः सः नारायणः परं ब्रह्म एव अस्य गीताशास्त्रस्य विषयः। परमपुरुषः पुरुषोत्तमः नारायणः अस्य शास्त्रस्य विषयः। तमेव अर्थं विनिर्धार्य परमाचार्याः यामुनाचार्याः उपपादयन्ति। तत् संगृहीतं श्लोकम् अर्थपूर्णरूपेण अस्मत्कृते अवबोधयितुमेव एतद् उपपादितम्। इति शास्त्रार्थसंग्रहश्लोकस्य। किं शास्त्रं? गीताशास्त्रं। नाम गीतार्थसंग्रहश्लोकः। गीतार्थसंग्रहश्लोकः कः चेत् एक एव श्लोकः। स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः। एकेन पदेन वक्तव्यं चेत्, एकेन वाक्येन वक्तव्यं चेत् गीताशास्त्रे परं ब्रह्म नारायणः समीरितः। स नारायणः कीदृशः? भक्तिगोचरः, भक्त्येकगोचरः। स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः। स्वधर्मज्ञानवैराग्याभ्याम् इयं भक्तिः साध्या। तादृश भक्त्याः भक्तियोगस्य एकस्य एव अयं गोचरो भवति। अतः अयं भक्तियोगैकगम्यः, ध्यानैकगम्यः, निरन्तर अनुसन्धानैकगम्यः। तदपि सा भक्तिः स्वधर्मज्ञानवैराग्यसाध्यः भवेत्। इतरविषयकवैराग्यं भवेत्, तदानीमेव परमपुरुषे रतिः। परमपुरुषे रतिरभूत् चेत् इतरविषयकवैराग्यं स्वतः एव सिद्धं भवति। प्रेम्णा परमपुरुषे यः लीनः तत्कृते इतरत् सर्वं तुच्छाय कल्पते। इतरविषयकवैराग्यं यदा जागर्ति तदानीमेव परमपुरुषे प्रेमातिशयः जायते। अथवा यदा च परमपुरुषे प्रेमातिशयः जागृतः तदानीमेव इतरविषयवैराग्यं भवति। तदितरविषयवैराग्यमपि सामान्यं रूपं न स्यात्। कदाचित् अस्मत्कृतेपि चाञ्चल्यरूपेण चञ्चलभावरूपेण इतरविषयवैराग्यं जागृतं भवति। ते तत् कार्याय न भवति। अतः स्पष्टयति तद्वैराग्यमपि स्वधर्मज्ञानं, स्वस्य धर्मः,
स्ववर्णाश्रो आश्रमोचित धर्माचारादिकं निखिलमपि एवञ्च ज्ञानं परमपुरुषविषयकज्ञानं विना ज्ञानं समुत्पन्नं वैराग्यं तत् केवलं नाममात्रं भवति। तादृश वैराग्येन साध्या या भक्तिः तैलधारावदविच्छिन्नस्मृतिसन्ततिरूपं परमपुरुषविषयकं ध्यानम् अनुसन्धानं तेनैव सः परमपुरुषः प्राप्यः गोचरः भवति, तदानीं साक्षात्कृतः भवति। अतः परमपुरुषसाक्षात्कारः एव गीतायाः विषयः। तत्तादृशगीतार्थसङ्ग्रहश्लोकस्य प्रपञ्चनमिह क्रियते। किमिति? परं ब्रह्म नारायणः इत्येवं रूपेण नारायणः समीरितः उक्तैः प्रकारैः समाख्यात्रयमस्यैव सङ्गतमिति च उदाहरन्। उक्तेष्वर्थेषु च सामञ्जस्यं समाख्यात्रयं च प्रतिपादयन् प्रमाणयन्। परत्वमपि एतस्मिन्नेव, ब्रह्मशब्दवाच्यत्वमपि एतस्मिन्नेव, नारायणशब्दवाच्यत्वमपि एतस्मिन्नेव। तत् कुत्र प्रतिपादितं? येष नारायणः श्रीमान् प्रथितः पुरुषोत्तमः। एष एव परं ब्रह्म इति कुत्र प्रतिपादितं? परं ब्रह्म परं धाम पवित्रं परमं भवान् इति अग्रे गीतायाम् उपपादयति। प्रथितः पुरुषोत्तमः इत्यपि अग्रे वदति। एतत् सर्वमपि एकविषयकमेव। परं ब्रह्मापि कृष्णः, नारायणः अपि कृष्णः, पुरुषोत्तमः अपि कृष्णः। परं ब्रह्म इति एका समाख्या, नारायणः इति अपरा समाख्या, पुरुषोत्तमः इति अपरा समाख्या इति आहत्य समाख्यात्रयम् आख्यानम् अभिधानं। सम्यक् परमपुरुषस्य आख्यानं येभिः त्रिभिः शब्दैः, ब्रह्मशब्देन, नारायणशब्देन, पुरुषोत्तमशब्देन च अभिहितः कः? सः कृष्णः। समाख्यात्रयमपि एकस्मिन्नेव तस्मिन् श्रीकृष्णे सारथिरूपेण विराजमाने अन्वेति। कृष्णैकविषयत्वं च दर्शयन् परं ब्रह्म पुरुषोत्तमो नारायणः। कः? श्रीकृष्णः। अभेदश्रुतीनां भेदश्रुतीनां घटकश्रुतीनां कारणशोधक उपासनश्रुतीनां च निष्कृष्टमर्थं संगृह्णाति। कुत्रचित् श्रुतौ भेदेन अभिहितः, कुत्रचित् अभेदेन अभिहितः, कुत्रचित् घटकश्रुतिः भेदेन अभेदेन च अभिहितः एष एव इति शरीरशरीरिभावप्रतिपादकश्रुतयः शोधकवाक्यानि शुद्धरूपेण येनमेव परमपुरुषं परं ब्रह्माणं परमपुरुषं परमात्मानं
इदं वाक्यं प्रतिपादयति इत्येवं रूपेण दर्शयितुं योग्यरूपेण विद्यमानश्रुतीनां बलेन प्रतिपाद्यः सः एकः एव कृष्णः। ब्रह्मशब्देन, नारायणशब्देन, पुरुषोत्तमशब्देन सर्वत्रापि अभिधीयमानः अयं श्रीकृष्णः। निष्कृष्टमर्थं संगृह्णाति किमिति परं ब्रह्म पुरुषोत्तमो नारायणः। तत्र पुरुषोत्तमशब्देन स्वापेक्षया यज्जगतीतले भिन्नं वर्तते तेभ्यः सर्वेभ्यः अपि अयम् अतिरिक्तः। पुरुषेष्वपि उत्तमः। पुरुषशब्दोक्त्या एव अचेतनात् भिन्नः इति ज्ञायते। पुरुषोत्तमः इत्युक्त्या पुरुषाः ये चेतनाः वर्तन्ते तेभ्यः अपि अतिरिक्तः इति ज्ञायते। नाम सर्ववैलक्षण्यं पुरुषोत्तमशब्देन ज्ञायते। एवञ्च सर्वत्रापि श्रुतिषु सामानाधिकरण्येन ब्रह्म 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 इत्येवं रूपेण उच्यमानं भवति। अतः सर्वसामानाधिकरण्यं ब्रह्मशब्देन ज्ञायते। सर्वसामानाधिकरण्यं ब्रह्मशब्देन, सर्ववैलक्षण्यं पुरुषोत्तमशब्देन, एवञ्च नारायणशब्देन सर्वान्तर्यामित्वं नाराणाञ्च सर्वेषाम् अयनम् आधारस्थानम् आश्रयस्थानं सर्वेषामपि अन्तः प्रविश्य नियन्तृत्वम् एतादृशं सर्वान्तर्यामित्वं नारायणशब्देन गम्यते। यथा विष्णुशब्देन सर्वव्यापकत्वरूपोऽर्थो ज्ञायते तथा। अतः स्पष्टयति ब्रह्मशब्देन सामानाधिकरण्यार्थः, सर्वसामानाधिकरण्यार्थः, सर्वसामानाधिकरण्यं ब्रह्मशब्देन, सर्ववैलक्षण्यं पुरुषोत्तमशब्देन, सर्वान्तर्यामित्वं नारायणशब्देन इति परं ब्रह्म पुरुषोत्तमो नारायणः। इति पदत्रयाभिप्रायः। अत एव अत्र प्रपञ्चबाधभेदाभेदादिना सामानाधिकरण्यं वदन्तो निरस्ताः। ये परं भेदाभेदादिकम् उपपादयन्ति, परमपुरुषस्य भेदोऽपि परमपुरुषस्य जगता सह, नाम जगद्भेदोऽपि अस्ति जगदभेदोऽपि अस्ति। कुतः इति चेत् श्रुतिः वक्ति पश्यन्तु इति भेदश्रुतेः आधारेण जगद्ब्रह्मणोः भेदम् उपपादयन्ति, अभेदश्रुतेः आधारेण जगद्ब्रह्मणोः अभेदम् उपपादयन्ति। तर्हि जगद्ब्रह्मणोः कः सम्बन्धः इति चेत् भेदाभेदः सम्बन्धः इत्येवं रूपेण उपपादयन्ति। अस्मत्सदृशं विशिष्टम् अभेदं न उपपादयन्ति। अद्वैतं सविशेषाद्वैतं विशिष्टाद्वैतं विशिष्टयोः अद्वैतं एवं रूपेण उपपादनं न कुर्वन्ति ते। अतः तेषां मतादिकं निखिलमपि अनेनैव निरस्तं भवति इति दर्शयति। सर्वसामानाधिकरण्यं सर्ववैलक्षण्यं सर्वान्तर्यामित्वम् एवम् उपपाद्यते। अतः भेदाभेदवादिनः सर्वेपि निरस्ताः भवन्ति। नाम भेदाभेदवादः
न अंगीकारार्हः भवति। विशिष्टाभेदवादः एव अत्र अंगीकारार्हो भवति। अतः विशिष्टाभेद अंगीकारात् सविशेषाभेद अंगीकारात् सविशेषाद्वैत अंगीकारात् भेदाभेदवादादिकं सर्वमपि दूरीकृतं भवति। तन्नारायणः परं ब्रह्म इत्युक्त्या एव सर्ववैलक्षण्यं यद् सर्वसामानाधिकरण्यम् एवं सर्वान्तर्यामित्वम् उपपादितं भवति। एवम् उपपादनात् एते पक्षाः निरस्ताः। एको ह वै नारायण आसीन्न ब्रह्मानेशानः इत्यारभ्य तत्र ब्रह्मा चतुर्मुखो जायत यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै। एको ह वै नारायण आसीत् न ब्रह्मा नेशानः इत्यारभ्य श्रुतौ स्पष्टम् उपपादितं भवति। कारणरूपेण सः एक एव आसीत्। एको ह वै आसीत् न ब्रह्मा नेशानः। अतः तस्य एकस्यैव कारणत्वम्, विशिष्टस्य तस्य एकस्य कारणत्वम्, अन्यथा स्वयं बहु भवति इति उपपादनम् अशक्यं स्यात्। एकाकी सः स्वस्मिन् विद्यमानमेव खलु विस्तारयेत्। स्वस्मिन् विद्यमानमिति चेत् तदानीं सः एकाकी अभिन्नरूपेण एकाकी वर्तते। नाम स्वस्मिन् विद्यमानं तं जीवं पृथक् कृत्य दर्शयितुं न शक्नोति, तथा ऐक्यं प्राप्य भवति। एवम् एकवद्भावः, तादृशः एकः नारायणः सूक्ष्मचिदचिद्विशिष्टं ब्रह्म तदेकमेव आसीत्। न ब्रह्मा नेशानः। न ब्रह्मा इत्युक्ते चतुर्मुखादयः न, ईशानः रुद्रादयः अपि न। यतोहि ब्रह्मादिस्तम्भपर्यन्तं निखिलं जगत् सृजति इत्येव खलु श्रुतिर्वक्ति। सः परमपुरुषः सृजति जगत् ब्रह्मादिस्तम्भपर्यन्तं। तदानीं सृष्टिप्रक्रियायामेव उपपादि यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति सर्वं तस्मै। प्रकर्षेण तस्य हिताय नाम प्रजापतिः सः चतुर्मुखः ब्रह्मा यो वर्तते, तस्य हिताय प्रकर्षेण उपदिशति, प्रहिणोति। इदम् अयं वेदः, एतदाधारेण भवान् सम्पूर्णं जगत् सृजस्व, त्वं सृजस्व हे ब्रह्मन् इति चतुर्मुखमुद्दिश्य उपपाद्य तत्कृते वेदोपदेशं करोति। अतः उक्तं तस्मै वेदान् प्रहिणोति इत्याद्युक्त करणकलेवर प्रदान हितोपदेष्टृत्वादिकम्। तस्य चतुर्मुखस्य कृते करणकलेबरादिकं यच्छति, दत्वा हितोपदेशमपि करोति। अयं वेदः हितोपदेशः इति।
तं निमित्तं कृत्वा अस्मत् कृते अपि परमपुरुषेण हितोपदेशः वेदः मैन्युअल अस्माभिः कथं वर्तितव्यं कथं जीवितव्यं किं कर्तव्यं को हि उद्देशः इति स्पष्टं कर्तुं वेदादिकं यद् उपदिश्य अनुग्रहमकरोत् वेदादिकमित्युक्तत्वात् वेदेतिहासपुराणादिकं निखिलमपि तावदेव न एते आचार्यपरम्परायां भवन्ति एतान् आलोक्य तद्वत् त्वया वर्तितव्यम् इत्यपि भगवान् आदर्शरूपेण आचार्यपरम्परामपि परिपूर्णरूपेण अस्मत्कृते अनुग्रहमकरोत् यावत्पर्यन्तं प्रात्यक्षिकं उदाहरणं न भवति लैव् एग्जाम्पल्स् न भवति तावत्पर्यन्तं स्फुटं तु न भवति खलु अतः ऋषयः देवाः मुनयः आचार्याः साधवः एवं विभिन्नाः आदर्शरूपेण विद्यमानाः अस्मत्कृते अनुग्रहमकरोत् यो वै वेदांश्च प्रहिणोति चतुर्मुखस्य कृते तु केवलं वेदः अनुगृहीतः अस्मत्कृते तु दृष्टान्तरूपेणापि सर्वेपि ऋषयः आचार्याः अनुगृहीताः परमपुरुषेण अतः तदनुसृत्य अस्माभिः वर्तितव्यं जीवनं यापयितव्यं परमपुरुषस्य अनुसन्धानादिकं निखिलमपि तदनुसृत्यैव कर्तव्यम् अतः वेदशास्त्रे इतिहासपुराणाद्यनुगुणमेव सर्वैः अपि यत् भगवदनुसन्धानादिकं निखिलं कालक्षेपादिकं सर्वं कुर्वन्ति अतः जीवनमेव तत्तादृशं भवति परमपुरुषः एव करणकलेबरादिकं निखिलमपि अनुग्रहमकरोत् वेदादिकमपि अनुग्रहमकरोत् अतः तस्यैव हितोपदेष्टृत्वादिकमपि अभिप्रेत्याह ब्रह्मादिस्थावरां तमखिलं जगत् सृष्ट्वा कः नारायणः परं ब्रह्म ब्रह्मादिस्थावरां तमखिलं जगत् सर्वस्य कृतेऽपि करणकलेबरादिकं निखिलमपि सः एव अनुगृह्णाति तदीयकर्मानुगुणम् अस्मत्कर्मानुगुणम् अस्मत्कृते करणकलेबरादिकं शरीरादिकम् इन्द्रियादिकं निखिलमपि अनुगृह्णाति तावत् किम् अन्तर्विद्यमाननरनाड्यादिकं ग्रन्थ्यादिकं निखिलमपि अस्मत्कृते स एव अस्माकीन कर्मबन्धानुगुणम् अनुगृह्णाति सृजति सृष्ट्वा इति वदति स्वयं परमपुरुषः एव तस्य सर्वस्यापि सर्जनं करोति निखिलं सृष्ट्वा ब्रह्मसृज्यस्य स्थावरपर्यन्तस्य जगतः परमात्मसृज्यत्ववचनात् ब्रह्मादिकञ्चुकितः परमात्मा तत्सृजतीति सिद्धम् स्थावरान्तमखिलं नारायणः सृष्ट्वा इत्युक्तत्वात् सर्जनकारणत्वं तस्मिन् परमपुरुषे एव इति चेत् एषः चतुर्मुखः किं करोति इति चेत् सः चतुर्मुखः मध्ये व्यापाररूपेण भवति कञ्चुकिरूपेण भवति नाम एतद्वारा एतत् कञ्चुकं नाम तेली इति वदन्ति खलु स्यूतं
तस्मात् एतेषां सर्वेषां सर्जनं तद्वारा करोति। अतः केवलं सः चतुर्मुखः द्वारभूतः स्यूतरूपेण केवलं विद्यमानः, तद्वारा स एव सृजति। नाम परमपुरुषनियमनानुगुणमेव सः चतुर्मुखः सर्वं सृजति इत्यभिप्रायः। अतः सृष्टिस्थिति लयकर्तृत्वं निखिलमपि परमपुरुषे एव। स एव कर्ता निमित्तकारणं, स एव कर्ता उपादानकारणमपि स्वयंभू भवति खलु। ब्रह्मादिस्थावरान्तमखिलं जगत् सृष्ट्वा स्वेन रूपेणावस्थितः। सृष्ट्वा इति निमित्तकारणमुक्तं, स्वेन रूपेणैव अवस्थितः इति उपादानकारणं। स्वयमेव अवस्थितो भवति, स्वयमेव अवस्थितो भवति चेत् कस्यापि अन्यस्य प्रेरणया न भवति। स्वेच्छया एव परमपुरुषः अवतारं प्राप्नोति, प्रपञ्चरूपेण विस्तारं प्राप्नोति। स्वेच्छावतारं तत्प्रयोजनं च वक्तुं अनवतारदशायां प्रयोजननिर्वृतिं दर्शयति। अनवतारदशायां तत्प्रयोजननिर्वृत्तिं दर्शयति स्वेन रूपेणावस्थितः। अवतारदशा अनवतारदशा, न अवतारः अनवतारः। रामकृष्णादिरूपेण अवतारः, ब्रह्मादिरूपेण अवस्थानं, ब्रह्मादिरूपेण अवस्थितः। अतः अवतारदशायां तु प्रयोजनं भवति। किं? दुष्टशिक्षणं शिष्टरक्षणम्। अत्र तु प्रयोजनं नास्ति, तत्प्रयोजनं नास्ति। यत् तत्प्रयोजन अनिर्वृत्तिं दर्शयति स्वेन रूपेण। किमपि प्रयोजनं नास्ति तत्र, स्वेनैव रूपेण अवस्थितो भवति। अवस्थानस्य कृते किमपि प्रयोजनं नास्ति, प्रयोजन अनिर्वृत्तिं दर्शयति। पश्यतु, प्रयोजननिर्वृत्तिः, प्रयोजन अनिर्वृत्तिः। अवतारे तु प्रयोजनं भवति, दुष्टशिक्षणं शिष्टरक्षणम् इति। अत्र प्रयोजनं नास्ति, विनैव प्रयोजनं केवलं सः परमपुरुषः स्वेन रूपेणैव अवस्थितो भवति। स्वेनेत्यादिना अगोचेन रूपेणावस्थितः ब्रह्मादिदेवमनुष्य ध्यानाराधनाद्यगोचरः। ब्रह्मादि स्थावरान्तं न ब्रह्मादिदेवमनुष्याणां चतुर्मुख ब्रह्मा इंद्रादिदेवाः वयं मनुष्याः ब्राह्मणक्षत्रियवैश्यशूद्रादिरूपेण विद्यमानाः समेषां सर्वेषां कृते अगोचररूपेणैव अवस्थितो भवति। अस्मासु अस्ति परन्तु अस्मत्कृते गोचरीभूतो न भवति। देवेष्वपि सः परमपुरुषः अस्ति परन्तु अस्मत्कृते गोचरीभूतो न भवति।
भवत्सु अपि अस्ति, एतस्मिन् स्थावरादि जगति अपि वर्तते, परन्तु गोचरीभूतो न भवति। ब्रह्मादि स्थावरान्तं निखिलं जगत् सृजति, स्वेन रूपेणैव अवस्थितो भवति। अवस्थितः ध्यानाराधनाद्यगोचरः। प्रत्यक्षरूपेण अवगतो न भवति, अव्यक्तत्वात् अगोचरत्वं न गोचरी भवति, नाम प्रत्यक्षीभूतो न भवति, व्यक्तरूपेण अवगतो न भवति। यथा भवान् करणकलेवरादिना अस्मत्कृते व्यक्तः, तथा परमपुरुषः एव भवद्रूपेण अवस्थितः, परन्तु परमपुरुष एव भवद्रूपेण अवस्थितः इति मत्कृते व्यक्तरूपेण गोचरीभूतः न भवति, ज्ञातः न भवति। यथोच्यते अगोचरत्वं यैर्लक्षणैरुपेतः स हरिरव्यक्तरूपधृक्, तैर्लक्षणैरुपेतौ हि व्यक्ताव्यक्तरूपधरौ युवाम्। ब्रह्मादिदेवेति वचनात् तदुपर्यपि बादरायणः सम्भवात् इत्यधिकरणे अर्थित्वसामर्थ्याभ्यां समर्थितं ब्रह्मरुद्रेन्द्रादिदेवाजातीनामपि परमात्मोपासनाधिकारित्वं सूचितम्। ब्रह्मादिस्तम्भपर्यन्तम् इत्युक्तम्। अतः ब्रह्मादि इति चेत् देवमनुष्यादि सर्वं तत्तद्रूपेण अवस्थितो भवति। देवानां कृते अपि गोचरीभूतो न भवति, चतुर्मुखस्य कृते अपि गोचरीभूतो न भवति, अस्मत् कृते अपि गोचरीभूतो न भवति, व्यक्तरूपेण दृष्टो न भवति। नाम अहमपि यावता परमपुरुषस्य अधिगमनार्थं प्रवृत्तो न भवामि, तावत्पर्यन्तं मत्कृतेपि मदन्तः एव विद्यमानः परमपुरुषः मत्कृते साक्षात्कृतो न भवति। तथा देवस्य अंतर्यामिरूपेणैव इन्द्रादीनां चतुर्मुखादीनां ब्रह्मरुद्रादीनामपि अंतर्यामिरूपेण विद्यमानः सः परमपुरुषः देव रुद्र इन्द्रादीनां कृतेपि गोचरीभूतः न भवति, साक्षात्कृतः न भवति। अतः यथा वयम् उपासनस्य कृते अधिकारिणः, तथा देवादयोऽपि अधिकारिणः, तथा ब्रह्मरुद्रादयोऽपि अधिकारिणः एव। तदुपर्यपि बादरायणः सम्भवात्। ब्रह्मादीनामपि देवादीनामपि ब्रह्मोपासने अधिकारः अस्ति। कुतः सम्भवात्? अर्थित्वसामर्थ्ययोः सत्त्वात् इत्यर्थः। यथा अहं परमपुरुषस्य अर्थी, तथा इन्द्रादयोऽपि परमपुरुषस्य अर्थिनः। यथा अहम् उपासने सामर्थ्यवान्, तथा तेपि इन्द्रादयः चतुर्मुखादयः अपि उपासने सामर्थ्यवन्तः। अर्थित्वं तेष्वपि वर्तते, सामर्थ्यमपि वर्तते, अतः तेपि उपासने अधिकारिणः एव। अर्थित्वसामर्थ्ययोः सम्भवात् मनुष्याणाम् उपरि एव वर्तन्ते देवादयः, तेपि उपासनाधिकारिणः एव। तदुपर्यपि कुतः? तदुपर्यपि सम्भवति। सम्भव कुतः? सम्भवात्।
कः अङ्गीकरोति मन्यते बादरायणः मन्यते ब्रह्मादि देवेति वचनात् ब्रह्मादि देवाः तदुपर्यपि संभवात् इत्यधिकरणे अर्थित्व सामर्थ्याभ्यां यत् समर्थितं ब्रह्मरुद्रादि देवजातीनामपि किं परमात्मा उपासना अधिकारित्वं तदत्र सूचितं भवति। कुत्र ब्रह्मादि इत्यादि उक्त्या ब्रह्मादि देवमनुष्याणां ध्यानाराधनाद्यगोचरः सन् सः नारायणः परमपुरुषः। अतः ध्यानाराधनादिषु ब्रह्मादीनामपि अधिकारोऽस्ति। ब्रह्मादि इत्युक्तत्वात् ब्रह्मदेव रुद्रादयः अपि इन्द्रादयः अपि उपासनाधिकारिणः इति यत् तत्र ब्रह्मसूत्रे समर्थितं तदपि अत्र उपपादितं भवति। ब्रह्मादिस्थावरान्तमखिलं उत ध्यानाराधनाद्यगोचरः इत्युक्त्या ब्रह्मादिदेवानामपि ब्रह्मादिदेवमनुष्याणाम् इत्युक्त्या इत्यर्थः। स्वप्रयोजनाभावे कथं प्रवर्तते अतः अपारकारुण्य इत्यादि तत्कथमिति अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः। आसन्।